ओंकारोबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तम्। बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण अष्टम स्कंध नवमोध्याय। मोहिनी रूपधारी भगवान को द्वारा अमृत बंटन। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। श्रीशुक उवाच ते अन्योन्योतो असुरापात्रं हरन्तश्चक्षुसौहृदा क्षिपन्तो दस्युधर्मान् आयान्तीं ददृशु स्त्रियम्। अहो रूपमहो धाम अहो अस्यानवं वय इति ते तामभिद्रुत्य पप्रुज्यार्थ ततो हृत्सया। कात्मन् कञ्जपलालाक्षी पलासाक्षी कुतो वा किं चिकीर्षसि कस्यासि वदवामोरु मत्रन्तीव मनांसिनः। कात्वं कञ्जपलासाक्षी कुतो वा किं चिकीर्षसि कस्यासि वदवामोरु मत्रन्तीव मनांसिनः। न वयं त्वामरैर्गत्यैः सिद्धगन्धर्वचारणैः नास्पृष्टपूर्वां जानीमो लोकेशैश्च कुतो नृभिः। नूनं त्वं विधिना शुभ्रो प्रेक्षितासि शरीरिणां सर्वेन्द्रियमनःप्रीतिं विधातुं सघृणेन किम्। सा त्वं न स्पर्धमानानाम् एकवस्तुनिमानिनि ज्ञातिनां बद्धवैरिणां संविद्वस्व सुमध्यमे। वं कश्यपदायादा भ्रातरः कृतपौरुषा विभजस्व यथा न्यायं नैव भेदो यथा भवेत्। इत्युपमन्त्रितो दैत्यैः मायाजोषीत् मपुरुहरिः
रहस्य रुचिरापाङ्गैर्निरीक्षन् निगमब्रवीत्। श्रीभगवानुवाच कथं कश्यपदायादाः कुशल्यां वै सङ्गता विश्वासं पण्डितो जातु कामिनीषु न जातिः। शालाभृकाणां स्त्रीणां च स्वैरिणीनां सुरद्विष सख्यन्याहुरनित्यानि नूत्रं विचिन्वताम्। श्रीशुकोवाच इति ते खेलितस्तस्य आस्तस्त्वमनसो घुरा जह सुहार्गगम्भीर ददुष्टामृतभाजनम्। इति ते खेलितस्य आस्तस्त्वमनसो सुरा जहसुर्भावगम्भीरं तदुश्चात् अमृतभाजनम्। ततो गृहीत्वा अमृतभाजनं हरिर्बभास ईषत्स्मितशोभया गिरा यदि भूपेत्यं कुत साधु वा कृतं वयावो विभजे सुधामिभम्। इति अभिव्याहृतं तस्य आकर्ण्यासुरपुङ्गवा अप्रमाणवितस्तस्यात् तथ्येतम् अन्वमन्यसम्मताम्। इति अभिव्याहृतं तस्य आकर्ण्यासुरपुङ्गवः अप्रमाणवितस्तस्यात् स्यात् तथ्येतन्नमसम्मताम्। अथोपस्य कृतस्नान भूत्वा च हविषा नलं दत्त्वा गोविप्रभूतेभ्यो कृतस्वस्त्ययनाद्वये यथोपजो संवासांसि परिधायातानि ते कुशेषु प्राविशन् सर्वे प्राग्रे स्वभिभूषिताः प्राङ्मुखेषु उपविष्टेषु सुरेषु जितिजेषु च धूपामोलितशालायां जुष्टायां माल्यदीपकैः तस्यां नरेन्द्रकरघोरसद्दूल श्रोणीतटाळ सगतिर्मदविह्वलाख्ये सा कूजति कनकपुरसिञ्चितेन कुम्भस्तने कलशपाणिरथा बिभेष तां श्रीसखीं कनककुण्डलचारुकर्ण नासाकपोलवदनां परदेवताख्यां संवीक्ष्य सम्मुमुः रुच्यसिस्मितवीक्षणेन देवासुरा विगलितस्तनपट्टिकान्ताम् असुराणां सुधादानं सर्पाणामिव दुर्नयं मत्वा जातिनृशंसानां न तं व्यभजदच्युतः कल्पयित्वा पृथक् पङ्क्ति उभयेषां जगत्पति तांश्च उपवेशयामास स्वेषु स्वेषु च पङ्क्तिषु दैत्यान् गृहीतकलशो वञ्चयन्नुपसञ्चरैः दूरस्थान् पाययामास जरामृत्युहरां सुधाम् ते पालयन्तसमयम् असुराः सकृतं नृप तूष्णीमासनकृतस्नेहा स्त्रीविवादजुगुप्सया तस्यां प्रणया पायकातरः बहुमानेन च आबद्धा नोचुः किञ्चन विप्रियम् देवलिङ्गप्रतिच्छन्न स्वर्भानुर्देवसंसदि प्रविष्ट सोमम् अपीव चन्द्रार्काभ्यां च सूचितः चक्रेण क्षीरोधारेण जहार पिबत शिरो हरिस्तस्य कबन्धस्तु सुधया प्लावितोपपत् शिरस्त्वं मरतां नेतम् अजोग्रहम् अतिक्लृपत् जस्तु पर्वणि चन्द्रार्का अवविधावती वैराधी प्रीतप्राये मृते देवैर्भगवान् लोकभावन पश्यतां सुरेन्द्राणां स्वरूपं जगृहे हरिः एवं सुरासुरगणा समदेशकाल यत्त्वर्थकर्म तयोपि फले विकल्पा तत्रामृतं सुरगणा फलमञ्जसोपूर्जत्पादपङ्कजरज श्रयणन्न दैत्याः जज्जुज्यते सुकर्ममनोवचोभिर्देहात्मजादिषुभिस्तत्सत् पृथक्त्वात् तेरैव सद्भवति यत्क्रियते पृथक्त्वात् सर्वस्य तद्भवति मूलनिषेचनं जज्जुज्यते सुकर्ममनोवचोभिः देहात्मजातिषु निभिस्ततः सत् पृथक्त्वात् तैरेव सद्भवति यत्
क्रियते पृथक्त्वात् सर्वस्य तद्भवति मूलनिषेचनं यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने नवमोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।